చెమ్ము నీకు చిన్న చెమ్ముతో నీళ్ళు ఏదో చెమ్ము అది అది దారా చుట్టూ भद्राचा कृष्णवेणी जगोत्तमी भागीरथी विख्यात पंचगंगा परके तथा समुद्र प्रसाद ज्ञान पूजा द्रव्यान् संप्रोक्ष्य एवं आत्मानं संप्रोक्ष्य ज्ञानम् ओम गणानाहं त्वा गणपतिं हवामहे कविं कवीनामुपमस्रमस्तमं ज्येष्ठाजं ब्रह्मणां ब्रह्मणस्पतः आनश्वन्वन्नोऽधिसादं श्रीमन्महागणाधिपतये नमो नमः इति ईशान्यस्थाने महागणदेवताभ्यो नमः नमस्कारां समर्पयामि ओम ह्रीं नमो भगवते वास्तुपुरुषाय मह्यं मेधां प्रयच्छ स्वाहा ओम नमो असनीते पुनरस्माः चक्षुप्रभरामि देहि भोगं जोक्ष्मस्येमधुरमच्युतं तमयते प्रियान् स्वस्ति अमृतमे प्राणतमयदासमुपगते स्वस्तिरो भव वरदो भव सुमुखो भव सुप्रसन्नो भव चिरासन गुरु प्रसीद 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 वास्तुदेवताभ्यो नमो नमः ध्यायामि ध्यानं समर्पयामि वास्तुदेवताभ्यो नमो नमः श्रीदेवस्माः चक्षुप्रभरामि देहि भोगं जोक्ष्मस्येमधुरमच्युतं तमयते प्रियान् स्वस्ति अमृतमे प्राणतमयदासमुपगते वास्तुदेवताभ्यो वास्तुदेवतां मावाहयामि स्थापयामि पूजयामि प्राग्भागे अग्निमावाहयामि कुबेरमावाहयामि यर्दिमावाहयामि वरुणवायुव्यामवारुणमावाहयामि वायुव्यामवाहयामि कुबेरमावाहयामि ईशानमावाहयामि मध्यस्थाने वास्तुपुरुषमावाहयामि स्थापयामि पूज्य स्वस्तिरो भव वरदो भव सुमुखो भव सुप्रसन्नो भव यदोक्तजिह्वया स्थिरासनं कुरु प्रसीद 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 वास्तुदेवताभ्यो नमो नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनं परिकल्पयामि नवत्वसिंहासनं समर्पयामि पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे सुधाचुनि परिकल्पयामि अदस्नापयामि आपोहिष्टामयो भवः तानवूढ्यददातनमः हिरणा जक्षदेव शिवतमोरसः तस्य वाजदेहनः औषधीरेव मातरः तस्मा अरङ्गमायुवक्षजन्मद आपो जनेदाचनः शुद्धोदकस्नानसमर्पयामि स्नानानन्दशुद्धाचमसमर्पयामि वस्त्रं समर्पयामि तदङ्गत्वेनाः त्वाम् आपोहिष्टामयो भवः तानवूढ्यददातनमः हिरणा जक्षदेव शिवतमोरसः तस्य वाजदेहनः उषधीरिव मातरः तस्मा अरङ्गमायुवक्षजन्मद आपो जनेदाचनः शुद्धोदकस्नानं समर्पयामि सत्यो जातं प्रवद्यामि सत्यो जाताय वै नमो नमः भवे भवेनादि भवेद्भवस्सु मां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमोन्मनाय नमः अघोरेभ्यो दघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्तेस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवोम् ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यवभूतोतैषवे नमः नमस्ते स्तुधन्वने बाहुभ्यामुतते नमः या तहिष शिवतमा शिवं भगवते धनुः शिवासरव्याया तव तया नो रुद्रमृडय या ते रुद्रशिवा तनुरघोरा पापकासिनी तया नस्तनुवा सन्तमया गिरिसन्ताभिशाकसीः यामिषुं गिरिसन्तहस्ते विवर्ष्यस्तवे शिवाङ्गिरित्रत्रां कुरु माहिगंसेः पुरुषं जगतु शिवेन वचसा त्वा गिरिसाक्षावधामसि यथा न सर्वमिज्जगदयक्ष्मकं सुमना असतु अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषक् अहिङ्गुश्च सर्वाण्यम्भयं सर्वाश्च यादुधान्यः असो यस्ताम्रो अरुण उत बभ्रुष्यु मङ्गलः
रुद्रा अभितो दिक्षुः स्मृताः कं हेडहीमहे असव्यो वसर्पति नीलग्रीवो विलोहितः उतैनं गोपा दृशन्नुदहार्यः उतैनं विश्वा भूतानि सदुष्टो मृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे अधो ये अस्या सत्त्वानोऽहं तेभ्यो करन्नमः प्रपुञ्चधन्वनस्तुपयोराज्ञयोज्यां याष्टते हस्तैषवः पराता भगवो वप अवदद्यतनस्त्वगं सहस्राक्षसते शुधे निशीर्यसल्यानामुकाशिवो नः सुमना भव विद्यं दनुः कपर्धिनो विसल्यो भानवागम् उत अनेसन्नस्येषवाभुरस्य निषङ्गति या ते हेतुर्मेढुष्टमहस्ते बभूवते तनुः तयास्मान् विश्वतस्वक्ष्मया परिम्भुजा तताय धृष्णवेभ्यां तव धन्मने परिणेधन्मनो हेतिरस्मान् वुनक्तु विश्वतः अदोयिषु दिस्तवारे अस्मिन् निदेहितं शम्भवे नमः नमस्तेऽस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः ॐ तच्छम्योरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् शं नो अस्तु द्विपदे शं चतुष्पदे ॐ शान्ति शान्ति शान्तिः ॐ सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो भूत्वा अत्यदिष्टद्यसाङ्गुलं पुरुष एवेदगं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वशेषानः यदन्नेनातिरोहते एतावानस्य महिमा अधो जाज्ञायश्च पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्व उदेत् पुरुषः पादोऽसेहा भवात् पुनः ततो विश्वज्ञक्रामतु सनासने अभि तस्मात् विराट जायत विराजो अधिपुरुषः स जातो अत्यरिच्यत देवा यज्ञन्वतन्वत वसन्तो आस्यासीधाज्यं ग्रीष्म इद्मः शरद्दविः सप्त्यास्यं सत्रिदयः त्रिसप्तः समिधः कृताः देवा यज्ञन्तन्वानः अबन्धं परुषं पशुं तं यज्ञं बहिर्षि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा यजन्तां साध्यारुषयश्चये सप्त्यास्यासन् प्रदयः त्रिसप्तः समिधः कृताः देवा यज्ञन्तन्वानः अबन्धं परुषं पशुं तं यज्ञं बहिर्षि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्तां साध्यारुषयश्चये सप्त्यासन् सत्प्रदयः त्रिसप्तः समिधः कृताः देवा यज्ञन्तन्वानः अबन्धं परुषं पशुं तं यज्ञं बहिर्षि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्तां साध्यारुषयश्चये सत्या सर्वहुतः अजस्सामानि जज्ञिरे चन्द्रागंसि जज्ञिरे तस्मात् ज्ञाता अजावयः यत्पुरुषं यददुः कथिताव्यकल्पयन् मुखं किमस्य तो बाहु पावोरोपादाहुत्याते
ब्राह्मणस्य मुखमासीत् बाहुराजन्यः कृतः पूरो तद्वैश्यः पद्भ्यागं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षो सूर्यो अजायत मुखदिन्द्रस्राग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं श्रीष्णोऽर्थौ समवर्तत पद्भ्यां भूमिदः श्रोत्रात् तदा लोकाङ्गकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा न विवदन् यथास्ते दाता पुरस्ताद्यमुदा जहार चक्रः प्रविद्वान् प्रचितस्रतश्चः त्वमेवं विद्वानमृतः भवति नान्यः पन्था विद्यते यनाय प्रजापसति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य नेरा परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्यो वातपदे यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मणे रुचं ब्राह्मं जनयन्तः देवाग्रे तदब्रुवन् यद्वैश्यं ब्राह्मणो विद्यात् तस्य देव असन्वसे प्रेष्यते लक्ष्मीश्च पत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनो व्यात्तम् इष्टं मनीषाणाम् अमं मनीषाणां सर्वं मनीषाणां तच्छम्योरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जगातु भेषजम् सं नो अस्तु द्विपदे सं चतुष्पदे ॐ शान्ति शान्ति शान्तिः हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां महावह जातवेदो लक्ष्मीमणपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषाणहम् अश्वपूर्वां रथमद्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मां देवीं जुषतां कांसोऽस्मितां हिरण्यः प्राकारामार्द्रां ज्वलन्तीं तुप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिवोपह्वये श्रियं चन्द्रां प्रवासां यशसां ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये अलक्ष्मीर्मेणस्य तां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोद्भविल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्य अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मनिना सखः प्रातर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृत्युं ददातु मे क्षुत्पिपासामराज्येष्ठामलक्ष्मीं न्यासयाम्यहम् अभूतिमसमृद्धिं च सर्वानिर्नुत मे गृहात् गन्धद्वारां दुरादर्शां नित्यविष्टां करीशिनीम् ईश्वरीं सर्वभूतानां तामिवोपह्वये श्रियं श्रीर्मे भजतु लक्ष्मीर्मे नश्यतु ममाकूतिं वाचः सत्यमसीमहि पशूनां रूपमन्यश्रमयि श्रीशयतां यशः कर्धमेन प्रजा भूता मयि सम्भव कर्धम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपसृजन्तु स्निग्धानि चिक्रीतव समे गृहे निच देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां महावह जातवेदो लक्ष्मीमगामिनीं यस्यां हिरण्यं प्रभूतं गावो दासोऽश्वानोन् विन्देयं पुरुषानहम् यस्सुचिप्रयतो भूत्वा जुह्याराध्यमन्वहम्
श्रिय पंचन दर्शन च श्री काम सततं जपेतु भवतु सहनो भुनक्तु सह वीर्यं कर्वावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ओम शांति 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 भद्रं कर्णेभिः शृणुयामदेव भद्रं कर्णेभिः शृणुयामदेवाः भद्रं वाक्स्यभिर्यजत्राः श्रीरङ्गैः सुष्ठुवागंस्तस्तनूभिः व्यसेम देवं यदायुः द्रविणोधा विनसस्तुरस्य द्रविणोधासनरस्य प्रियं ततो द्रविणोधारातते द्रविणोधा वीरवद्मिषं नः द्रविणोधारासते दीर्घमायुः नवो नवो भवति जायमानोऽहनां केतुरशस्यामे चग्रे भागं देवेभ्यो विददात्ययाना प्रचन्द्रमा स्थिरसे दीर्घमायुः आप उन्नन्तु जीवसे दीर्घायुत्वाय वर्चसे यस्त्वा हृदा कीरिणामन्यमानो मर्त्यं मर्त्यं यो हवीमि तश्वेतकं सुकृतं लोकमग्ने जातिवेदकुलस्य शोनम् ओम श्री वास्तुपुरुषदेवताभ्यो नमो नमः अमृताभिषेकोऽस्तु कनकाभिषेकोऽस्तु रसाभिषेकोऽस्तु अमृतवट्टाभिषेकोऽस्तु ओम शांति शांति शान्तिः वस्त्रं समर्पयामि यज्ञोपवीतं समर्पयामि गन्धं परिकल्पयामि पुष्पं परिकल्पयामि अक्षते पुष्पे पूजयामि ओम लक्ष्म्यै नमः ओम यशोवत्यै नमः ओम कान्त्याय नमः ओम सुप्रियाय नमः ओम सुफलाय नमः ओम शिवाय नमः ओम सुभगाय नमः ओम शुक्रे नमः ओम ईढाय नमः ओम दान्याय नमः ओम प्राणाय नमः ओम विशालाय नमः ओम स्थिराय नमः ओम भद्राय नमः ओम जयाय नमः ओम निशाय नमः ओम विरजाय नमः ओम विभवाय नमः ओम शिखे नमः ओम पर्जन्याय नमः ओम जयन्त नमः पुरुषायुधं नमः सूर्य नमः सत्यं नमः वृषं नमः आकाशाय नमः वायु नमः पूषा नमः पितधा नमः पुरक्षतां नमः यमा नमः गन्धर्व नमः शृङ्गराज नमः पितरा नमः गौवारिका नमः सुग्रीवाह नमः पुष्पदन्ता नमः तेषा नमः पापं नमः रोगा नमः अग्निर्बुद्ध्या नमः मुख्यं नमः बल्ला नमः सोमा नमः सर्पं नमः अतिथि नमः इति नमः आपा नमः आपवस्सं नमः आर्यमा नमः सावित्रं नमः सविता नमः विवस्वा नमः विबुधादिपा नमः जयन्तं नमः मित्रं नमः राजक्ष्मा नमः रुद्रा नमः पृथ्वीधरं नमः ब्रह्मणं नमः शरके नमः विधारी नमः पूतना नमः पापराक्षसे नमः स्कंदा नमः हर्याम नमः जृम्बका नमः पिलिपिच्छं नमः इंद्राय नमः अग्निये नमः अग्निये नमः यमाय नमः यन्तिये वरुणाय नमः वरुणाय नमः वायुव्यै नमः कुबेराय नमः ईशानाय नमः ओम ह्रीं नमो भगवते वास्तुपुरुषाय नमः ओम ह्रीं नमो भगवते वास्तुपुरुषाय नमः ओम ह्रीं नमो भगवते वास्तुपुरुषाय नमः लक्ष्मीर्यशोर्वती कान्ता सुप्रिया सुकला शिवा शुभगा शुमुङ्गी शुभ्रा प्राच्यकोत्खतः आन्या प्राणविशाला च स्थिरा भद्रा जयस्मिता विरजा विभवा चैता आढ्या सौम्यमुखा स्मृतः श्री वास्तुपुरुष देवताभ्यो नमो नमः नानाविध परिमलपत्र पुष्पपूजां परिकल्पयामि ततः धूपमाग्रापयामि आग्रेय सर्वदेवानां धूपोऽयं प्रतिगृह्यताम् परिमलधूपमाग्रापयामि प्रत्यक्षदीपान् सन्दर्शयामि धूपदीपानन्तरमिति शुद्ध आचमनीं समर्पयामि नमः ततः नैवेद्यम् अन्नदान प्रसादं చెప్పారు सर्वेभ्यः सर्वधर्मेभ्यो नमस्ते ओम ह्रीं नमो भगवते वास्तुपुरुषाय नमः ओम वागीशाय विद्महे ब्रह्मपुत्रे धीमहि
मे कामान् कामकामाय मह्यम् कामेश्वरो वैश्रवणो वधातु ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् ॐ तत्पुरान् नमः अन्तश्चरति भूतेषु गुहायां विश्वमूर्तिषु त्वं यज्ञस्त्वं वषट्कारस्त्वगम् इन्द्रस्त्वगं रुद्रस्त्वगं विष्णुस्त्वगं ब्रह्मस्त्वगं प्रजापतिः त्वं तदा पापो ज्योतिरसोऽमृतं ब्रह्म भूर्भुवः ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुवान् भवति चन्द्रमा अपां पुष्पं पुष्पवान् प्रजावान् पशुवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति अग्निर्वा अपामायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति वायुर्वा अपामायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति पर्जन्यो वा अपामायतनम् आयतनवान् भवति यः पर्जन्यस्यायतनं वेद आयतनवान् भवति यः पर्जन्यस्यायतनम् आयतनवान् भवति आपो वा पर्जन्यस्यायतनं वेद आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति चन्द्रमा अपामायतनम् आयतनवान् भवति यश्चन्द्रमसा आयतनं वेद आयतनवान् भवति आपो वा चन्द्रमसा आयतनम् आयतनं वेद आयतनवान् भवति नक्षत्राणि वा अपामायतनम् आयतनवान् भवति आपो वै नक्षत्राणाम् आयतनं वेद आयतनवान् भवति आपो वै नक्षत्राणाम् आयतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति संवत्सरो वा अपामायतनम् आयतनवान् भवति यः संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वा संवत्सरस्यायतनम् आयतनवान् भवति य एवं वेद योऽप्सुनाभं प्रतिष्ठितां वेद प्रत्येव तिष्ठति किं त्वद्विष्णोर्भरमाहुः अक्षरादीप्तिरुच्यते सहस्रपरमा देवी शतमूला शताङ्कुरा सर्वगम्हार्तमे पापं दूर्वा दुःस्वप्ननाशिनीम् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवम् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् वाग्मीदेशाय विद्महे वास्तुदेवाय धीमहि तन्नो वास्तुः प्रचोदयात् वास्तुपुरुषदेवताभ्यो नमो नमः पार्थंभव राहि मां कृपया देवा शरणागतवत्सल अन्यदा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्षो महेश्वर अंदर కూడా శిరసు దృష్ట్యా మనసా వచసా తథా పద్భ్యాం కరాభ్యాం కర్ణాభ్యాం ప్రణామః సాష్టాంగ ఉచ్యతే అపరాధ సహస్రాణి క్రియంతే అహర్నిశం మయా దాసోహం ఇతి మాం మత్వా క్షమస్వ वास्तु पुरुषाय देवताय नमो नमः
ఆత్మ ప్రదక్షిణ సాష్టాంగ నమస్కార అపరాధ నమస్కార పూర్వక ప్రార్థనా పూర్వక నమస్కారాన్ సమర్పయామి పూజాంతి శస్త్రమాచ్ఛాదయామి చంద్రాన్ వీచయామి నృత్యం దర్శయామి గీతం శ్రావయామి వాద్యం ఘోషయామి ఆందోళకాన్నారోహయామి అశ్వన్నారోహయామి మూషికాన్నారోహయామి సంస్రాజోపచార దిక్చోపచార క్రియోపచార మంత్రోపచార పూజాం సమర్పయామి యస్య స్తుత్యానామోక్త్యా తపః పూజా క్రియాదిషు న్యోన్య సంపూజ్ఞాదంతే తమచ్యుతం మంత్రహీనం క్రియాహీనం భక్తిహీనం పరమేశ్వరిత్వోత్తమయా దేవ పరిపూర్ణం తతస్తుత్యానయ ధ్యాన ఆవాహనాది షోడశోపచార పూజయా చ భగవాన్ సర్వాత్మకః యజ్ఞేశ్వర సుప్రీతః ప్రసన్న వరదా భవంతు భవంతు సర్వం యజ్ఞేశ్వరార్పణమస్తు సర్వేభ్యః